सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमस्य दशकस्य द्वितीयः श्लोकः। महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्। पदच्छेदः। महार्णवविघूर्णितं कमलम् एव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कः एषः कमलोदरे महति निस्सहायः हि अहं कुतस्वित् इदम् अम्बुजं समजनि इति चिन्ताम् अगात्। अन्वयः। सः महार्णवविघूर्णितं तत् कमलं केवलमेव विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् महति कमलोदरे निस्सहायः हि एषः अहं कः इदम् अम्बुजं कुतस्वित् समजनि इति चिन्ताम् अगात्। अत्र पूर्वस्मात् श्लोकात् कमलोद्भवः इति पदम् अनुवृत्य योजनीयम्। सः कमलोद्भवः महार्णवविघूर्णितं तत् कमलं विलोक्य। महार्णवविघूर्णितं महान् च असौ अर्णवश्च महार्णवः तत्र विघूर्णितम् एकीभूय वर्तमाने महति समुद्रे कम्पितं भ्रमितं तरङ्गाणां चलनेन कम्पितं तत् पूर्वोक्तं कमलं पद्मं केवलमेव विलोक्य एकम् आश्रयरहितम् एवकारेण कमलातिरिक्तस्य पदार्थान्तरस्य व्यवच्छेदः कमलम् एव विलोक्य अवलोक्य वीक्ष्य तदुपाश्रयं तस्य उपाश्रयं तस्य कमलस्य अधिष्ठानभूतं तव तनुं तु नालोकयन् तव भगवतो विष्णोः तनुं तु शरीरं तु नालोकयन् नापश्यन् अपश्यन् सः चिन्ताम् अगात्। तस्य चिन्ताप्रकारम् अग्रे आह। कमलोद्भवः चिन्तयति महति कमलोदरे निस्सहायः हि एषः अहं कः इदम् अम्बुजं कुतस्वित् समजनि इति। महति कमलोदरे महति विशाले विस्तीर्णे कमलोदरे कमलस्य उदरे कमलकर्णिका मध्ये निस्सहायः एकाकी हि तु अर्थे एषः अहं कः इदं दृश्यमानम् एतत् अम्बुजं कमलं कुतस्वित् कस्मात् अधिष्ठानात् स्वित् वितर्के इदम् अम्बुजं कस्मात् अधिष्ठानात् समजनि उत्पन्नं सञ्जातं सम्पूर्वात् जनि प्रादुर्भावे लुङ्लकारे रूपम् इति इत्यनेन प्रकारेण सः कमलोद्भवः चिन्ताम् अगात् विचारं प्राप। भागवते श्लोकोऽस्ति तस्माद्युगान्तश्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमु लोकतत्त्वं नात्मानमद्धा विददादिदेवः। युगान्तश्वसनावघूर्ण जलोर्मिचक्रात् युगावसानवायुना कम्पित तरङ्गसमूहात् तस्मात् सलिलात् जलात् विरूढम् उद्भूतं लोकतत्त्वं कञ्जं लोकसारांशं पद्मम् उपाश्रितः आदिदेवः ब्रह्मा आत्मानम् अद्धा सम्यक् न अविदत् न ज्ञातवान् अहं कः इति सः न जानाति स्म। अग्रे उच्यते क एष योऽसावहमब्जपृष्ठ एतत् कुतो वा अब्जमनन्यदप्सु अस्ति
हि अधस्तादिह किञ्चन एतदधिष्ठितं यत्र सतानुभाव्यम्। अब्जपृष्ठे कमलमध्ये यः असौ एषः अहं कः। अप्सु जलेषु अनन्यत् एतत् अब्जं कुतः वा। अधस्तात् इह अत्र एतत् अधिष्ठितं किञ्चन किमपि अस्ति हि यत्र सता वर्तमानेन अनुभाव्यम् ऊहनीयम् इति। कमले स्थितः अहं कः, अस्मिन् जलमात्रशेषे प्रदेशे कुतः इदं कमलम् उत्पन्नम् इति सः न ज्ञातवान्। तस्य कमलस्य अधस्तात् अधिष्ठानभूतं किमपि वस्तु स्यात्, यतः अधिष्ठानं विना अधिष्ठेयवस्तु न भवति। कार्यरूपेण दृश्यमानस्य कमलस्य उत्पत्तिस्थानं किमपि कारणद्रव्यं भवेत् नूनम् इति ब्रह्मा अचिन्तयत् इति भागवतश्लोकसारः। अत्र नारायणीये उच्यते, सः ब्रह्मा तस्मिन् महति एकार्णवे कम्पमानं केवलं पद्मम् अवलोकयन्नपि तस्य अधिष्ठानभूतं भगवतो विष्णोः शरीरं न दृष्टवान्। अतः निस्सहायः सः कोऽहम् इदम् अब्जं कुतः समजनि इत्येवं चिन्ताधीनः समभवत् इति सारः। महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।